द्वितीयः सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सकशिष्यो महामुनिः। यदावत्पूजितस्तेन देवर्षिर्नारदस्तदा आपृष्ट्यैवाप्यनुज्ञातः स जगाम विहायसं। समुहूर्तं गति तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यास्तद्विदूरतः। स तु तीरं समासाद्य तमसाया महामुनिः शिष्यमाहस्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम्। अकर्दममिदं तीर्थं भरद्वाज निसायमा रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। यस्य तां कलशस्तातदीयतां फल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम्। एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायश्च तमुनिस्तस्य फल्कलं नियतो गुरोः। सशिष्यहस्तादाय फल्कलं नियतेन्द्रियः विचचारः पश्यंस्तत्सर्वतो विपुलं वनं। तस्याभ्यासेतु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रौञ्चयोश्चारुनिस्वनं। तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जगान वैरनिलयो निषादस्तस्य पश्यतः। तं शोणितपरीताङ्गं वेष्टमानं महीतले भार्या तु निगतं दृष्ट्वा रुराव करुणां गिरं। वियुक्तापतेनातेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै। तथा तु तं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्य कारुण्यं समपद्यता। ततः करुणवेदित्वा दधर्मोऽयमिति द्विजः निशाम्य रुदितिं क्रौञ्चीमिदं वचनमब्रवीत्। मा निषादप्रतिष्ठां त्वमगमक्शाश्वतीः समाः यत्क्रौञ्चमिथुनादिकमवधीः काममोहितं। तस्यैवं ब्रुवतश्चिन्ता बभूव कृधि वीक्षतः शोकार्तेनास्य शकुने किमिदं व्याकृतं मया। चिन्तयन् स महाप्राज्ञश्चकारमतिमान्मतिं शिष्यं चैवाब्रवीद्वाक्यमिदं समुनिपुङ्गवः। पादबद्धोऽक्षरसमस्त्रन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा। शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमं प्रतिचक्राकसंहृष्टस्तस्य तुष्टो भवद्गुरुः। सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन्नर्धमुपावर्तत वै मुनिः। भरद्वाजस्ततस्तिष्यो विनीतः श्रुतवान् मुनेः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। सप्रविश्याश्रमपदं शिष्येन सह धर्मवितु उपविष्टः कथाचार्याश्चकारध्यानमास्थितः। आजगाम ततो ब्रह्मलोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजस्द्रष्टुं तं मुनिपुङ्गवम्। वाल्मीकिरथं दृष्ट्वा सकसोत्थाय वाग्यतः प्राञ्जलिः प्रयतो भूत्वा तस्थौ परमविस्मितः। पूजयामास तं देवं पाद्यार्घ्यासनमन्दनैः प्रणम्य विधिवश्चैनं पृष्ट्वा नामयमव्ययम्। अधोपविश्य भगवानासने परमार्चिते वाल्मीकये महर्षये संदिदे शासनं ततः
ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् सर्वलोकपितामहे तत्कथेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रगणबुद्धिना यस्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव मुहुः क्रौञ्चीमुपश्लोकमिमं पुनः जगावन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रकसन्मुनिपुङ्गवम् श्लोक एव त्वया बद्धो नात्र कार्या विचारणा मच्चन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती रामस्य चरितं सर्वं कुरु त्वं ऋषिसत्तमा धर्मात्मनो गुणवतो लोके रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदाश्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रीः राक्षसानां च सर्वसः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदिवारकः तच्चाप्यविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम् यावत् दास्यन्ति गिरयः सरितश्च महीतले तावत् रामायणकथा लोकेषु प्रचरिष्यति यावत् रामायणकथा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमधश्च त्वं मुल्लोकेषु निवस्यसि इत्युक्त्वा भगवान् ब्रह्मो तत्रैवान्तरधीयता ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च पृषविस्मिता समाक्षरैश्चतुर्भिर्यक्पादैर्गीतो महर्षिणा सोऽनुव्याकरणात् भूयश्लोकश्लोकत्वमागतः तस्य बुद्धिरियं जाता वाल्मीकिर्भावितात्मनः कृष्णं रामायणं काव्यमीदृशैः करवाण्यकम् उदारवृत्तार्धपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारधीर्मुनिः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये बालकाण्डे 2 सर्गः।